వందే సంస్కృతమాతరం సేభ్య సుప్రభాతం స్వస్తి శ్రీప్లవనామ సంవత్సరక్ల ద్వితీయా సోమవాసరస్ తదను ఏకవింశ్విసహస్రతమవర్షస్ జూలై దినాంకస్య వార్తాసు भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका रजनीप्रिया वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः अमेरिकायां विद्यमानानां विदेशीछात्राणां वीसाकालपरमिति विधानं जो बैडेन् सर्वकारः ह्यः स्थगितवान् अर्थात् इतः परम् अमेरिकायां पठितुं वीसाकालपरिमितिः नास्ति एतेन निर्णयेन ना अमेरिकायां विद्यमानाः द्विलक्षाधिकाः विदेशीछात्राः सन्तुष्टाः अभवन् भारतस्य इस्रो अन्तरिक्षपरिशोधनासंस्था आगामि आगस्ट् मासस्य द्वादशदिनाङ्के प्रातः जी वन् नाम कृत्रिमोपग्रहमेकम् अन्तरिक्षे प्रावेशयितुं प्रयत्नं करोति एतेन कृत्रिमोपग्रहेण सीमाप्रान्तेषु सर्वेक्षणचित्राणि प्रकृतिविपदां सूचनाः च यथाशीघ्रं प्राप्तुं शक्ष्यामः इति भारते विद्यमानाः अलोपथी वैद्यछात्राः स्वीयस्नातकविद्यायाः पठनान्ते भारतस्य योगम् आयुर्वेदं युनानि सिद्ध होमियोपति सोवारिक्पा इत्यादिषु अंशेषु यं कमपि अंशमेकं स्वीकृत्य अवश्यं पठेयुः इति राष्ट्रीयचिकित्सायोगः ह्यः प्रकटितवान् केरलराज्यस्य शबरिमलदेवालयम् अस्य मासस्य सप्तदशदिनाङ्कात् पञ्चदिनानि यावत् उद्घाटयिष्यामः इति आलयाधिकारिणः ह्यः सूचितवन्तः एतेषु दिनेषु प्रतिदिनं करोना ऋणात्मकपत्रकसहितेभ्यः केवलं पञ्चसहस्रभक्तेभ्यः एव स्वामिनः दर्शनाय अनुमतिं परिकल्पयिष्यन्ति इति जनसङ्ख्यायाः नियन्त्रणाय उत्तरप्रदेशस्य सर्वकारः विनूतनतया एकस्मिन् कुटुम्बे द्वौ बालौ पर्याप्तौ यदि कुटुम्बे अधिकाः बालाः सन्ति तर्हि सः कुटुम्बः सर्वकारीय उद्योगं सर्वकारस्य सर्वविध अर्थसाहाय्यं च प्राप्तुम् अनर्हः भविष्यति इत्येवं परह्यः प्रकटितवान् गङ्गासागरे अल्पपीडनमेकम् अभिभूतमिति कारणात् आन्ध्रप्रदेशस्य कोस्ताप्रान्ते दिनद्वयं यावत् अतिवृष्टेः सम्भावना तथैव रायलसीमाप्रान्ते साधारणवृष्टेः सम्भावना इति च पर्यावरणशाखा ह्यः सूचितवती तेलङ्गाणायां गतदिनद्वयात् पूर्वम् इण्टर् विद्यामण्डलिना प्रतिपादितं सर्वकारीयकलाशालासु संस्कृतभाषायाः प्रावेशविषयम् अधिकृत्य राज्ये विद्यमानाः सर्वे संस्कृतोपन्यासकाः सहर्षतां प्रकटितवन्तः किन्तु केचन सङ्कुचितभावजालयुक्ताः जनाः संस्कृतभाषायाः व्याप्तिम् असहमानाः पत्रिकासु लेखान् लिखन्ति तथापि संस्कृतोपन्यासकाः निष्ठया संस्कृतं सर्वेषां संस्कृतं सर्वत्र इत्यनेन भावनया सर्वेभ्यः इण्टर् संस्कृतभाषायाः माधुर्यं प्रदातुं प्रयत्नं कुर्वन्तः सन्ति इति वार्ताः अद्यतनं सुभाषितम् सारं वित्तादृतं वाचः कीर्तिधर्मौ तथायुषः परोपकारणं कायात् असारात् सारमाहरेत् भावः जीवने मनुष्यः असारयुक्तेभ्यः सारयुक्तान् विषयान् समुपार्जयेत् यथा धनम् अशाश्वतम् अतः दानं कृत्वा कीर्तिं सम्पादयेत् वाचः सत्यम् आयुषः धर्मं शरीरेण परोपकारं कृत्वा च सम्पादयेत् इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः मातृभाषाणां मातृभाषा देवभाषा इयं संस्कृतभाषा